श्रीशैलेशतया पात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये माता शरणं प्रपद्ये अस्मद्गुरोः श्रीशैलेशतया श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यो अशेषचिरचिद्वस्तुशेषिणे शेषशायिने निर्मलानन्तकल्याणनिधये विष्णवे नमः। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरति तत्परोपाध्यादीढं विवशपशुभस्यास्पदमिति श्रुतिन्यायापेतं जगति विततं मोहनमिदं तमो येनापास्तं स हि विजयते यामुनमुनिः। श्रीमद्वेदार्थसंग्रहे क्रमप्राप्तः षड्विंशः अथवा सप्तविंशो वर्गः द्वैताद्वैतिभिः वर्णितस्य दृष्टान्तस्य निराकरणम्। द्वैताद्वैतवादिनः इमे भास्कराः तन्मते श्रोत्रेन्द्रियदृष्टान्तः दीयते, तस्य दृष्टान्तस्य निराकरणं कुर्वन्ति, तदपि वैशेषिकमतानुगुण्येन। तत्कथमिति आलोकयामः। वैशेषिकमतानुसारेण निराकरणं कृत्वा वेदान्तानुसारेणापि तस्य निराकरणं कृत्वा दर्शयन्ति। तदादौ अस्य प्रकरणस्य पारायणं निरवयवस्यैव आकाशस्य श्रोत्रेन्द्रियत्वेपि इन्द्रियव्यवस्थावत् ब्रह्मण्यपि व्यवस्था उपपद्यत इति चेत् न वायुविशेषसंस्कृतकर्णप्रदेशसंयुक्तस्यैवाकाशप्रदेशस्य इन्द्रियत्वात् तस्य च प्रदेशान्तराद् भेद अनियमेपि इन्द्रियव्यवस्था उपपद्यते। आकाशस्य तु सर्वेषां शरीरेषु गच्छत्सु अनियमेन सर्वप्रदेशसंयोगः इति ब्रह्मणि उपाधिसंयोगप्रवेश अनियमः एव। आकाशस्य स्वरूपेणैव श्रोत्रेन्द्रियत्वम् अभ्युपगम्यापि इन्द्रियव्यवस्था उक्ता। परमार्थतः तु आकाशो न श्रोत्रेन्द्रियम्। वैकारिकवत् वैकारिकात् अहंकारात् एकादशेन्द्रियाणि जायन्ते इति हि वैदिकाः। यथोक्तं भगवता पराशरेण तैजसानीन्द्रियाण्याहुः देवा वैकारिकादश। एकादशं मनश्चात्र देवा वैकारिका स्मृताः इति। अयमर्थः वैकारिकस्तेजसो भूतादिरिति त्रिविधो अहङ्कारः। स च क्रमात् सात्विको राजसस्तामसश्च। तत्र
तामसात् भूतादेः आकाशादीनि भूतानि जायन्ते इति सृष्टिक्रममुक्त्वा तैजसाद् राजसाहङ्कारात् एकादशेन्द्रियाणि जायन्ते इति परमतमुपन्यस्य सात्विकाहङ्काराद् वैकारिकाणि इन्द्रियाणि जायन्ते इति स्वमतमुच्यते। देवा वैकारिका स्मृताः इति देवाः इन्द्रियाणि एवम् इन्द्रियाणाम् आहङ्कारिकाणां भूतैश्च आप्यायनं महाभारते उच्यते। भौतिकत्वेऽपि इन्द्रियाणाम् आकाशादिभूतविकारत्वात् विकारत्वादेव आकाशादिभूतपरिणामविशेषाः व्यवस्थिताः एव शरीरवत् पुरुषाणाम् इन्द्रियाणि भवन्तीति। तदत्र भास्करमतम् औपाधिकभेदाभेदवादः। उपाधिवशात् भवति इत्युक्तम्। तदानीं घटाकाशः मठाकाशः इत्येवं रूपेण भवति। तत्र घटः यथा औपाधिकः उपाधिवशात् भवति, वस्तुतः आकाशः एक एव, तथा अत्रापि ब्रह्मगत अज्ञानं यद्वर्तते तत् औपाधिकः दोषः, उपाधिवशादागतः दोषः। ब्रह्मणि एव विद्यमाना अविद्यारूपदोषः इति नास्ति, उपाधिवशादागतः दोषः। यथा कुड्यादि उपाधिवशात् आकाशे भेदः, तथा अयं भेदः। उपाधिः अपगच्छति चेत् भेदः अपगच्छति। अतः शाङ्कराद्वैतापेक्षया भास्कराद्वैते औपाधिकः भेदः अङ्गीकृतः। तदानीमपि ब्रह्मणि निर्दोषत्वं तु न सम्भवति। ब्रह्मण्येव अविद्या इति चेत्, परन्तु ब्रह्मणि उपाधिः इति एते द्वैताद्वैतवादिनः भास्कराः। उपाधिः इत्यागतः चेत् दोष एव खलु। अतः दोषस्य विद्यमानत्वात् ब्रह्मणि निर्दोषत्वम् इत्याकारकं न सिद्ध्यति इत्युक्तम्। तदानीं पश्यन्तु, श्रोत्रेन्द्रियं तु आकाशमेव। आकाशं तु एकमेव, विभुः। तथापि आकाशमेव श्रोत्रेन्द्रियं। कुत्र विद्यमानं? श्रोत्रेन्द्रिय स्थाने विद्यमानं यद्वर्तते तदेव आकाशं खलु श्रोत्रेन्द्रियम्। इन्द्रियव्यवस्था
आकाशे एव उपाधिवशाद् यथा भवति तथा ब्रह्मणि एव उपाधिवशात् भेदः भवति। अयं मनुष्यः, अयं वृक्षः, अयं घटः, इदं भवनम् इति भेदो भवति। यदा च उपाधिः अपगच्छति तदानीं भेदोऽपि अपगच्छति। यदा च इन्द्रियम् अपगच्छति नाम मनुष्यः नष्टो भवति, अयं देहः नष्टो भवति, तदानीं श्रोत्रेन्द्रियान्तर्गत आकाशम् इत्येवं रूपेण न भवति। बहिराकाशं श्रोत्रेन्द्रियान्तर्भूतम् आकाशम् उभयमपि एकमेव भवति, यतोहि उपाधिः अपगतः। अतः निरवयवस्य आकाशस्य, आकाशं तु निरवयवं, तथापि तस्य आकाशस्यैव श्रोत्रेन्द्रियत्वं वदन्ति अपि। श्रोत्रेन्द्रिय कर्णचक्षुष्कुल्यवच्छिन्न आकाशस्य श्रोत्रेन्द्रियत्वात् इति। कर्णः श्रोत्रेन्द्रियं कर्णः इति, तत्र कोटरमस्ति खलु, वक्रकोटरादिवत् अन्तः, तत् कथमस्ति इति चेत् षष्कुल्लीवत्, यथा षष्कुली भक्षणं भवति तदन्तः एवं एवं रूपेण भवति खलु, तद्वत् अत्रापि अन्तः कोटरः। तत्र षष्कुल्यवच्छिन्नस्य तदन्तर्गतस्य आकाशस्यैव श्रोत्रेन्द्रियत्वम्। आकाशमेव श्रोत्रेन्द्रियमिति चेत् बहिर्विद्यमानम् आकाशं श्रोत्रेन्द्रियं भवति वा? न भवति। कर्णषष्कुल्यवच्छिन्न आकाशमेव श्रोत्रेन्द्रियं भवति। यदा च कर्णषष्कुली अपगच्छति तदानीं श्रोत्रेन्द्रियं नष्टं। कुतः? आकाशं बहिर्विद्यमानम् अन्तर्विद्यमानम् उभयमपि एकमभूत्। अतः आकाशस्यैव श्रोत्रेन्द्रियत्वं यथा तथा ब्रह्मण्यपि उपाध्या भेदव्यवहारः भवति। अयं गुरुः, अयं शिष्यः, इदं व्याख्यानम्, इदं पुस्तकम्, एते प्रजाः, एताः प्रजाः, एते जनाः, एते विद्यार्थिनः, एवं प्रपञ्चे भेदः भवति, घटपटादिव्यवहारः भवति। भेदेनैव व्यवहारः, भेदो अपगते, भेदे अपगते व्यवहारः। अतः यथा इन्द्रियव्यवस्था वर्तते तद्वदेव उपाधिसम्बन्धात् एषा व्यवस्था। वायुविशेषसंस्कृतकर्णप्रदेशसंयुक्तस्यैव आकाशप्रदेशस्य इन्द्रियत्वम्। आकाशप्रदेशः एव खलु इन्द्रियम्। तदपि तत्र वायुविशेषसंस्कारः, वायुविशेषः कर्णषष्कुल्यवच्छिन्ने तत्प्रदेशे अन्तः किञ्चित् कथं भ्रममाणम् अन्तः निर्गच्छति, तरङ्गन्यायेन अपगच्छति, गच्छति अन्तः। तदानीं शब्दः श्रुतः। यथा वायुविशेषः अन्तः प्रविशति तथा शब्दः आयाति। घ इत्युक्तं चेत् तदानीं कर्णषष्कुल्यवच्छिन्ने वायुविशेषः तत्र प्रसरति, तदानीं सः शब्दः घा इत्येवं रूपेण भवति। एवञ्च वायुविशेषस्य आधारेण तदा वायुविशेषस्य सञ्चारः तदन्तः भवति चेत् तदानीं शब्दः श्रूयते, तदेव श्रोत्रेन्द्रियम् इत्येवं रूपेण उच्यते। तस्य च प्रदेशान्तरात् भेद अनियमे। देखिए, बहिर्विद्यमान देशः इंद्रियस्य कर्णषष्कुल्यन्तर्गतः देशः
उभयमपि एकं चेत् श्रोत्रेन्द्रियमिति व्यवहारः एव न स्यात्। श्रोत्रेन्द्रियव्यवस्था एव प्रदेशान्तरात् अयं प्रदेशः भिन्नः, अतः इदं श्रोत्रेन्द्रियम्, अन्यथा इदं श्रोत्रेन्द्रियमेव न भवति। इदं एतत् कर्णषष्कुल्यवच्छिन्नं तत्र तरङ्गरूपेण वायुविशेषः शब्दम् अवगच्छति, आगतं वायुविशेषं शब्दविशेषरूपेण अवगच्छति, शृणोति, अतः इदं श्रोतेन्द्रियं श्रवणमेव तद्वारा भवति, बहिर्विद्यमान आकाशेन न भवति। यदि तत्र भेदः नाङ्गीक्रियते तर्हि बहिर्विद्यमान आकाशः अन्तर्विद्यमान आकाशः उभयमपि एकमेव स्यात्। इदम् इन्द्रियं तदिन्द्रियात् भिन्नम् इति व्यवहारः एव न स्यात्। परन्तु अस्ति कर्णषष्कुल्यवच्छिन्नमेव आकाशं श्रोत्रेन्द्रियं, बहिर्विद्यमानं विपुलम् आकाशमपि श्रोत्रेन्द्रियं न, श्रोत्रेन्द्रियात् भिन्नमेव। तस्मात् शब्दः न श्रूयते, अन्तर्गतात् एतस्मात् एव शब्दः श्रूयते इति व्यवस्था तु अस्ति एव लोके। यदि आकाशे श्रोत्रेन्द्रिय अन्तर्गते आकाशे भेदः नाङ्गीक्रियते तदानीं श्रोत्रेन्द्रियव्यवस्था एव अपगच्छति। एतदाधारेणैव श्रोत्रेन्द्रियव्यवस्था उपाध्याधारेण अन्तर्गत आकाशं षष्कुल्यवच्छिन्नम् आकाशं, तत् षष्कुल्यवच्छिन्नत्वमस्ति खलु, तदेव तत्र उपाधिः। तदाधारेणैव बहिर्विद्यमान आकाशात् अन्तर्विद्यमान आकाशे भेदः। एवम् इदं इदं ब्रह्मतत्त्वं यद्वर्तते तत् चिन्मयं शान्तम् एकस्वरूपं ज्ञानमयं ज्ञानस्वरूपं, तत् उपाधिवशात् भिन्न भिन्न रूपेण भवति। उपाध्यपगते कर्णषष्कुल्यपगते बहिर्विद्यमानम् आकाशम् इदमाकाशम् उभयमेकमेव, श्रोत्रेन्द्रियमिति व्यवस्था न भवति। आकाशस्य तु सर्वेषां शरीरेषु गच्छत्सु अनियमेन सर्वप्रदेशसंयोगः इति ब्रह्मण्यपि उपाधिसंयोगप्रदेश अनियमः एव। यदि उपाधिवशादेव आकाशः इत्येवं रूपेण उच्यते, उपाधिवशादेव इति उच्यते, तदानीम् इन्द्रियम् इति व्यवस्थापि न भवति। इदम् आकाशं पश्यन्तु, सर्वाणि शरीराणि गच्छन्ति अपगच्छन्ति इति चिन्तयन्तु। सर्वेषां शरीरेषु गच्छत्सु शरीरम् अपगतं चेत् सर्वं प्रदेशं निखिलमपि एकं भवति, अतः आकाशमेकमेव। अत्र तु उपाधिः उपाधिसंयोगप्रदेशः इत्येवं रूपेण भेदो नास्ति। उपाधिवशात् इत्युच्यते, परन्तु उपाधिसंयोगः भवति अतः भेदः इति तु न उच्यते। उपाधिः ब्रह्मणि अस्ति अतः भेदः इति खलु उच्यते। ब्रह्मणि अस्ति इत्युक्तं चेत् ब्रह्मणि किमस्ति? उपाधिरस्ति, तर्हि दोषः अस्ति इत्यर्थः।
एतस्य संयोगः वियोगः इति दर्शयितुं न शक्यते। यतोहि विद्यमानं तु तत्त्वम् एकमेव ब्रह्म, तस्मिन् इयमुपाधिः। एतस्य ब्रह्मतत्त्वस्य एतस्मिन् भागे उपाधिः, अन्यस्मिन् भागे न उपाधिः इत्यपि दर्शयितुं न शक्यते। यतोहि ब्रह्मतत्त्वं निरवयवम् एकमेव तत्त्वं, तत् विभुतत्वम्। अत्र तु शरीरस्य आधारेण प्रदेशभेदः उच्यते। शरीरान्तः शरीरं, शरीरस्य एकस्मिन् भागे मुखं, मुखस्य तस्मिन् दक्षिणपार्श्वे अथवा पश्चिमपार्श्वे वामपार्श्वे कर्णषष्कुल्यवच्छिन्न आकस्थानं, तत्र इन्द्रियम् इत्येवं रूपेण व्यवहारः। प्रदेशभेदः भवति शरीरस्य आधारेण। तादृशप्रदेशभेदः ब्रह्मणि उपपादयितुं न शक्यते। एकं ब्रह्म, निरवयवं ब्रह्म, निर्गुणं ब्रह्म, चिन्मात्रं ब्रह्म, तस्मिन् एकत्र उपाधिः इति प्रदेशभेदः सूचयितुं शक्यते वा? यदि सूच्यते तर्हि ब्रह्मणि अंशः अङ्गीकृतः, यथा वयम् अङ्गीकुर्मः अंशः जीवः, अंशः अचित्, अंशः शरीरम् इति। अतएव वयं ब्रह्मणि अंशांशिभावम् अङ्गीकुर्मः। अंशभूते शरीरे चेतने अचेतने च उपाधिः दोषः। अंशीभूते शरीरिणि परमपुरुषे ज्ञानस्वरूपे तस्मिन् दोषः नास्ति, उपाधिः नास्ति। तादृशरूपेण तु भवन्तः नाङ्गीकर्तुं शक्नुवन्ति, न अङ्गीकुर्वन्ति। एकमेव ब्रह्म, एकमेव शरीरं, निर्जीवानि इतराणि शरीराणि, सर्वस्य मिथ्यात्वात् इति खलु उच्यते। अतः ब्रह्मणि उपाधिसंयोगप्रदेश अनियमः अपि स्यात्। कथमपि भवन्तः इन्द्रियवत् अत्र उपाधिसम्भवः इत्यपि वक्तुं न शक्नुवन्ति, श्रोत्रेन्द्रियवत् इत्यपि वक्तुं न शक्नुवन्ति। किञ्च श्रोत्रेन्द्रियम्, आकाशम्, एतत् सर्वं पश्यामः चेत् आकाशं तु भूतं, पञ्चभूतानां मध्ये एकम्। इन्द्रियं तु प्रकाशकं, देवः इत्येवं रूपेण श्रुतिषु गीयमानं। देवानाम् इन्द्रियाणाम् इत्येवं रूपेणैव व्यवहारः अपि अस्ति उपनिषत्सु। अतः दृष्टान्तः अयं यथाकथमपि भवद्भिः दत्तः, श्रोत्रेन्द्रियवत् उपाधिसम्भवः इति। परन्तु दृष्टान्तस्य अस्य वेदान्तमतानुसारेणापि योग्यता न सम्भवति। कथमिति दर्शयन्ति। तत्र तस्य तत्त्वस्य उत्पत्तिक्रमं पश्यन्तु। प्रकृतेर्महान् महतः अहङ्कारः, अहङ्कारात् पञ्चतन्मात्राणि पञ्चभूतानि इति खलु उच्यते। महतः अहङ्कारः, अहङ्कारः कः? सात्विकाहङ्कारः, राजसाहङ्कारः, तामसाहङ्कारः। तामसाहङ्कारात् भूतानां सृष्टिः,
सात्विकाहंकारात् इंद्रियाणां सृष्टिः, मध्ये विद्यमान राजसाहंकारः उभयोः अपि सहयोगं करोति। नाम राजसाहंकार सहकृतात् सात्विकाहंकारात् उत्पत्तिः, राजसाहंकार सहकृतात् तामसाहंकारात् भूतानाम् उत्पत्तिः। अतः तस्य कृते भूतादिः इत्येव नाम तामसाहंकारस्य। तद् उपपाद्य दर्शयन्ति। आकाशस्य स्वरूपेणैव श्रोत्रेन्द्रियत्वम् अभ्युपगम्यापि इन्द्रियव्यवस्था उक्ता। श्रोत्रेन्द्रियत्वम् आकाशस्य अभ्युपगम्यापि श्रोत्रेन्द्रियमेव इदम् आकाशम्, आकाशमेव श्रोत्रेन्द्रियं। कुत्र विद्यमानम् आकाशम्? एतत् प्रदेशविशेषे विद्यमानं कर्णशष्कुल्यवच्छिन्नम् तत् श्रोत्रेन्द्रियम् इत्येवं रूपेण व्यवस्था तत्र उपपादिता। तदेव वक्तव्यं सर्वैरपि। दार्शनिकैः तदि अङ्गीकर्तव्यमेव। यदि अन्यप्रदेशात् कर्णशष्कुल्यवच्छिन्नस्य तस्य आकाशस्य भेदः नाङ्गीक्रियते तर्हि इन्द्रियव्यवस्था एव न भवति, श्रोत्रेन्द्रियव्यवस्था एव न भवति। शब्दं शृणोति इत्यपि वक्तुं न शक्यते। गुरुः उपदिशति, शिष्यः शृणोति, अवगच्छति इत्यपि न स्यात्। लोकव्यवहारः एव सम्पूर्णः अपगच्छति। अतः तत्प्रदेशविशेष अवच्छिन्नं तत्स्थानं तदेव इन्द्रियं, तदाधारेणैव इन्द्रियव्यवस्था। यदा च इदं शरीरमेव अपगच्छति तदानीं यद् अयं देशः सः देशः इत्येवं रूपेण नियमः न भवति, अनियमः। तदानीं सर्वप्रदेशसंयोगः भवति। अतः उपाधिसंयोगः इति नास्ति। प्रदेशे भेदः नास्ति, अतः इन्द्रियमिति व्यवहारः न भवति। यदा च प्रदेशे भेदः शरीरस्य आधारेण समुत्पन्नः तदानीं तत्र इन्द्रियम् इत्येवं रूपेण व्यवस्था। ब्रह्मणि एतस्मिन् प्रदेशे उपाधेः सम्बन्धेन एवं सृष्टिः भेदः इति वक्तुं शक्यते वा? प्रदेशभेदः अपि नाङ्गीक्रियते। तदेव आक्षेपरूपेण तु दर्शितम्। अतः वदन्ति श्रोत्रेन्द्रियस्य आकाशस्य च उत्पत्तिक्रमं पश्यन्तु। आकाशं श्रोत्रेन्द्रियम् इति तु औपनिषत्क्रमेण नास्ति, वेदान्तक्रमेण नास्ति। कर्णशष्कुल्यवच्छिन्नस्य आकाशस्यैव श्रोत्रत्वात् इति वैशेषिकाणां नैयायिकानां मतं। परन्तु वेदान्तक्रमेण पश्यन्तु। वेदान्तक्रमेण आकाशं तामसं, तामसाहंकारेण भूतादिना समुत्पन्नं। श्रोत्रेन्द्रियं तु सात्विकं प्रकाशकं देवः इत्येवं रूपेण उच्यमानं। सात्विकाहंकारात् जायमानं तद्दर्शयन्ति, उपपादयन्ति। पश्यतु, परमार्थतः आकाशः न श्रोत्रेन्द्रियम्। आप वस्तुतः देखेंगे तो वेदांत दृष्टिया वयम् आलोकयामः चेत् आकाशः न श्रोत्रेन्द्रियम्। वैकारिकाहंकारात् एकादशेन्द्रियाणि जायन्ते इति हि वैदिकाः पराशरेण उक्तम्। तैजसान्नीन्द्रियाण्याहुः देवा वैकारिकादश। वैकारिकाः तत्र
वैकारिकः तैजसः भूतादिः इत्येवं रूपेण विभागः। सात्विक राजस तामसः इति त्रिविधः अहङ्कारकः। सात्विकाहङ्कारस्य कृते वैकारिकाहङ्कारः इति नाम, मध्ये तैजसाहङ्कारः, तदेव तैजसः इति नाम राजसाहङ्कारस्य, भूतादिः इति तामसाहङ्कारस्य नाम, तदेव वदन्ति। पश्यन्तु, पराशरस्य वाक्यं तैजसानीन्द्रियाण्याहुः देवा वैकारिका दश। देवाः इन्द्रियाणि, वैकारिकाः के दश। दश इन्द्रियाणि वैकारिकाः, एकादशं मनश्चात्र आगत्य आहत्य एकादश। देवाः वैकारिकाः स्मृताः। बोधो भवति वा न वा इति दृष्ट्या पुनः अयमर्थः इत्युपपादयन्ति आचार्याः। वैकारिकः तैजसो भूतादिः इति त्रिविधो अहङ्कारः। स च क्रमात् सात्विको राजसस्तामसश्च। नाम वैकारिकाहङ्कारः सात्विकाहङ्कारः, तैजसाहङ्कारः राजसाहङ्कारः, तामसाहङ्कारः भूतादिः। तत्र तामसात् नाम भूतादेः अन्तिमात् आकाशादीनि भूतानि जायन्ते इति सृष्टिक्रमः। अहङ्कारात् पञ्चभूतानि इति चेत् तामसाहङ्कारात् भूतादेः परस्तात् पञ्चमहाभूतानि आकाश वायु तेजः जलं तेजः यद् तेजः जलम् एवं पृथिवी। तदेव उक्तं तत्र आकाशाद् वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी। तत्रापि सूक्ष्मरूपेण तन्मात्रद्वारा एव इत्यादिकं तु वयं जानीमः एव। एकादश इन्द्रियाणि भूतादेः आकाशादीनि जायन्ते इति सृष्टिक्रमम् उक्त्वा तैजसात् राजसाहङ्कारादेव, तैजसाद् राजसाहङ्कारात् एकादशेन्द्रियाणि जायन्ते इति परमतमुपन्यस्य तत्र खण्डनं करोति। सात्विकाहङ्कारात् वैकारिकाणि इन्द्रियाणि जायन्ते। सात्विकाहङ्कारादेव जायन्ते इन्द्रियाणि, नाम वैकारिकादेव जायन्ते। तत्र तैजसाहङ्कारसहयोगः एव इति स्वमतमुच्यते। किमिति? देवा वैकारिका स्मृताः, देवाः इन्द्रियाणि कानि? दश एवञ्च मनः एकादश इति आहत्य, मनः एकं, दश इन्द्रियाणि, कर्मेन्द्रियाणि, ज्ञानेन्द्रियाणि, अन्तरिन्द्रियं मनः इति आहत्य एते देवाः वैकारिकाः इति स्वमतमेव उपन्यस्य उपपादयति। इति देवाः इन्द्रियाणि एवं इन्द्रियाणाम् आहङ्कारिकाणां भूतैश्च आप्यायनं महाभारते उच्यते। आहङ्कारिकाणां भूतैः आप्यायनमुच्यते। भौतिकाहङ्काराः यत् भौतिकत्वेपि इन्द्रियाणाम् आकाशादिभूतविकारत्वादेव आकाशादिभूतपरिणामविशेषाः व्यवस्थिताः एव शरीरवत् पुरुषाणाम् इन्द्रियाणि भवन्ति। भूतम् इत्याकारकं तु भौतिकं, भूतादिः पञ्चमहाभूतानि। इन्द्रियाणि भौतिकानि भवन्ति चेदपि एतेषाम् इन्द्रियाणाम् आकाशादिभूतविकारत्वात्। कथं विकारत्वम्? आकाशात् यत् शब्दतन्मात्रं, शब्दतन्मात्राद् वायुः, वायुः वायोः स्पर्शतन्मात्रं, स्पर्शतन्मात्रात् तेजः। तत्र
एतेषां भूतानाम् आप्यायकत्वमेव वर्तते, आप्यायनमेव वर्तते। भूतस्य केवलं तत्र पोषणं, श्रोत्रेन्द्रियं यद्वर्तते तत् श्रोत्रेन्द्रियं यद्यपि अहङ्कारिकं, परन्तु मूलतः सात्विकाहङ्कारात् जायमानं, तस्य तेजसाहङ्कारसहयोगः वर्तते। एवञ्च एतत् आकाशे आप्यायनं प्राप्नोति, आकाशात् आप्यायनं पोषणं प्राप्नोति। वायोः परस्तात् श्रोत्रेन्द्रियं पोषणं प्राप्नोति, आप्यायितं भवति। नाम तस्य भूतस्य सम्बन्धेन एतस्य पोषणं भवति। एवं चक्षुरिन्द्रियेण तस्य चक्षुरिन्द्रियस्य तस्मात् तेजोरूपात् भूतात् आप्यायनं भवति। अतः आप्यायनमात्रमेव तस्य, विकारस्तु सात्विकाहङ्कारस्य। अतः आकाशमेव इन्द्रियम् इत्येवं रूपेण तु यो विषयः विचारः वर्तते, परामर्शः वर्तते, सः परामर्शः पराशर अभिमतः नास्ति, औपनिषद्वाणी विलासात् समागतः नास्ति, वेदान्तसम्मतः नास्ति इत्यभिप्रायः। अतः दर्शयन्ति भूतपरिणामविशेषाः व्यवस्थिताः एव शरीरवत् पुरुषाणाम् इन्द्रियाणि। यथा अस्माकं शरीरस्य कृते इन्द्रियं भवति, तद्वत् तत्तद्भूतस्य कृते तत्तदिन्द्रियम् आप्यायकं, तदिन्द्रियेणैव तद्भूतम् अवगन्तुं शक्तं भवति, तत्कृते पोषणं भवति। परस्परं तत् इन्द्रियमपि तस्मात् पोषितं भवति, इन्द्रियादपि तद्भूतं पोषितं भवति। अतः आप्यायकत्वमेव तस्य, परन्तु तस्य तस्मात् जनिः नास्ति, तदेव एतत् इति नास्ति। आकाशमेव श्रोत्रेन्द्रियं न। अतः भवता उच्यते खलु, इन्द्रियम् आकाशमेव कर्णशष्कुल्यवच्छिन्नं श्रोत्रेन्द्रियम् इति वैशेषिकमतम् अवलम्ब्य भवता तदाधारेण आक्षेपः कृतः। सः आक्षेपोऽपि युक्तो नास्ति। तद्विना यत् श्रोत्रेन्द्रियम् इत्याकारकम् आकाशमित्युक्तं तदपि वेदान्तविरुद्धमेव। यत् औपनिषन्मत अनुसारित्वं तस्मिन् नास्ति इति कृत्वा तस्य मतस्य निराकरणम्। शरीरवत् पुरुषाणाम् इन्द्रियाणि भवन्ति तद्वत् इत्यर्थः। तदग्रे पुनरपि ब्रह्मसविकारत्वदूषणं यद्वर्तते, ब्रह्मणि दोषः इत्याकारकः, सः दोषः एवमेव भवति इत्यादिमपि। तत् कथमिति उपपादयति, तद् द्रष्टुं शक्यते इदानीमेव। ब्रह्मणि अच्छेद्ये निरवयवे निर्विकारे तु अनियमेन अनन्तदेहोपाधिसंसर्गदोषो दुष्परिहरः एव इति श्रद्दधानानामेवायं पक्षः इति शास्त्रविदो न बहुमन्यन्ते। स्वरूपपरिणामाभ्युपगमात् अविकारत्वश्रुतिर्बाध्यते, निरवध्यता च ब्रह्मणः शक्तिपरिणामः इति चेत् केयं शक्तिरुच्यते? किं ब्रह्मपरिणामरूपा उत ब्रह्मणो अनन्या कापीति? उभयपक्षेपि स्वरूपपरिणामो अवर्जनीय एव। ब्रह्मण्यच्छेद्ये निर्विकारे तु अनियमेन
अनंत हेय उपाधि संसर्ग दोषः दुष्परिहरः। ब्रह्म तो अच्छेद्यम निरवयवम अवयवरहितं विकाररहितं एकमेव तत् निर्गुणं शान्तं ज्ञानस्वरूपम्। तस्मिन् अयं प्रपञ्चभेदः वर्तते इति चेत् अनिवार्यरूपेण तस्मिन् दोषः भेदः वर्तते एव एकत्वात्। वयं तु ब्रह्मणि चित् अचित् इत्येवं रूपेण विशेषणद्वयस्य स्पष्टरूपेण अङ्गीकारात् औपनिषदि उपनिषदि प्रतिपादितरीत्या अङ्गीकारात् हेयसम्बन्धाः सर्वेपि तद्विशेषणे चिति अचिति च भवति। भवत्कृते तु इदम् अपरिच्छिन्नम् एकमेव ब्रह्म निरवयवं ब्रह्म। अतः तस्मिन् उपाधिसंसर्गदोषः अपि उपाधिवशात् भवति चेदपि उपाधिसम्बन्धात् यो दोषो भवति स च दोषः तस्मिन् भवत्येव। ये केचन भवन्तः वदन्ति इति कृत्वा श्रद्धया ओहो उपाधिगतदोषः ब्रह्मणि न भवति इत्येवं रूपेण केवलं श्रद्धया भवत्पक्षे विद्यमानश्रद्धया भवत् वचसि विद्यमानश्रद्धया स्वीकारं कुर्युः, परन्तु तद्भवितुमेव नार्हति। श्रद्धदानामेव एषः पक्षः, परन्तु शास्त्रविदः ये वेदवाणी विलासाद्याधारेण चिन्तनं कुर्वन्ति विचारविमर्शादिकं कुर्वन्ति ते तु न बहु मन्यन्ते। आपाततः शृण्वन्ति, परन्तु अन्ततो गत्वा तत् अङ्गीकर्तुमेव नार्हन्ति। यतोहि परिणामः कस्मिन् प्रपञ्चरूपेण ब्रह्मणि एव परिणामः। ब्रह्मणि एव परिणामः इति चेत् ब्रह्मणि एव खलु विकारः आगतः। वयं तु स्वरूपे विकारं परिणामं नाङ्गीकुर्मः। ब्रह्मस्वरूपात् भिन्ने तद्विशेषणे तच्छरीरे तदवयवे तच्चिति तदंशे चिति तदंशभूते अचिति परिणामः। भवत्कृते तु ब्रह्मस्वरूपे एव परिणामः। अतः इदं परं ब्रह्म निरवध्यं निर्विकारम् इत्यादि श्रुतेः अपि अन्वयं भवन्तः कर्तुमेव न शक्नुवन्ति। अतः सा श्रुतिः बाध्यते। निरवध्यता च बाधिता भवति। अवध्यता दोषता दोषरहितता अपि न भवति। दोषो भवत्येव तस्मिन्, यतोहि एकमेव ब्रह्म। परिणामो भवति चेत् तस्मिन्नेव अवध्यं, भेदः अपि तस्मिन्नेव, दोषः अपि तस्मिन्नेव। अतः निरवध्यतापि श्रुत्युक्तरीत्या प्रतिपादयितुं न शक्यते। अतः निरवध्यतापि बाध्यते। नाना परिणामः ब्रह्मणः शक्तिपरिणामः, तदीयं सामर्थ्यमस्ति खलु। तत् सामर्थ्यस्यैव परिणामः, तस्य परिणामो नास्ति, शक्तेरेव इति समाधानं कदाचित् वक्तुं शक्नुवन्ति। परन्तु का इयं शक्तिः? इयं शक्तिः ब्रह्मपरिणामरूपा अथवा ब्रह्मणः अनन्या ब्रह्मपरिणामरूपा इति चेत् शक्तिरपि ब्रह्मणः विकारः इत्येवं रूपेण अभूत्।
तत्रापि पुनः विकारः आगतः। स्वरूपे एव दोषः। ब्रह्मणः अनन्य